अहोबिले गारुडशैलमध्ये कृपावशात् कल्पितसन्निधानं लक्ष्म्या समालिङ्गितवामभागं लक्ष्मीः नृसिंहं शरणं प्रपद्ये। सभायै नमः। एकादश दिवसीय अन्तर्जालीय तर्कसङ्ग्रह न्यायबोधिन्यायाः कार्यशालायाः द्वितीयदिने वयं स्मः। अस्मिन् दिनेपि अस्माकम् अनुगृह्णातुम् आगतवद्भ्यः टी.के. नरसिंहन् महोदयेभ्यः स्वागतं व्याहरामि। तानहं सम्प्रार्थये यथा सौकर्यं अद्य दिन पाठान् पाठयन्तु इति। अत्र नमस्सभायै ह्यः केचन स्क्रीन् शेरिङ्ग् कृत्वा पुस्तकान् दर्शयितुं शक्यते वा इति पृष्टवन्तः। मया प्रयासः कृतः, परन्तु मम फोन् द्वारा पाठ्यते इति कृत्वा अत्र स्क्रीन् शेरिङ्ग् विषये किञ्चित् प्राब्लम् अनुभूतं। यतोहि लोडिङ्ग् इण्टर्नेट् प्राब्लम् अस्ति, अतः लोडिङ्ग् एव चलति, अतः क्षन्तव्यः। अतः अद्यापि एवमेव वाचा एव पाठः चलति। ह्यः अस्माभिः भवतां क्लेशः नास्ति चेत् स्वप्रवृत्ति वयं करिष्यामः। आम्, चिन्ता नास्ति, कर्तुं शक्यते। अत्र इदमस्ति, एतावता द्रव्यनिरूपणपर्यन्तभागः पाठितः। अग्रे गुणनिरूपणमस्ति। अत्र न्यायबोधिन्यां गुणनिरूपणविचारे तथा प्रसङ्गः नास्ति, तथापि तर्कसङ्ग्रहे यदुक्तमस्ति तत् स्थालीपुलागन्यायेन किञ्चित् दर्शयित्वा अग्रे गच्छामः। अत्र तर्कसङ्ग्रहपङ्क्तिः एवमस्ति: रूप रस गन्ध स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह शब्द बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्म संस्काराः चतुर्विंशतिर्गुणाः इति अस्ति। अत्र न्यायमते द्वितीयः पदार्थः भवति गुणपदार्थः। इमे च गुणाः चतुर्विंशतिसङ्ख्याकाः एतैः अङ्गीकृताः। नाम आदौ रूपं नाम कलर् आङ्ग्लभाषायाम्। एकैकस्यापि यथामति किञ्चित् डिस्क्रिप्शन् क्रियते मया, यथा ज्ञानम् आङ्ग्लभाषायाम्। अत्र रूपं नाम कलर्, रसः नाम टेस्ट् इति उच्यते खलु तत्, गन्धः नाम स्मेल्, स्पर्शः नाम टचिङ्ग् सेन्स्, संख्या नंबर्स, परिमाणं सैज, पृथक्त्वं नाम किमिति चेत् अयम् अस्मात् पृथक्, इस् डिफरेंट फ्रॉम दट् इति यत् ज्ञानम् आगच्छति तद् ज्ञानविषयः कश्चन गुणः अङ्गीकृतः। पृथक्त्वम् इति कश्चन गुणः, सः गुणः अयम्। अनन्तरं संयोगः नाम मेलनम् इति यत् उच्यते अस्माभिः तदेव। विभागः, संयोगनाशजनकः गुणः विभागः भवति। अनन्तरं परत्वं नाम गृहे अस्माभिः प्रयुज्यते खलु, अयं ज्येष्ठभ्राता अयं च कनिष्ठभ्राता इति सादृशम्। इदानीमपि वयं प्रयोगं कुर्मः। सः दूरे अस्ति, सः परः, भो अमेरिका मध्ये अस्ति, सः परः अस्ति, अस्माभिस्तु अत्रैव ग्रामे स्थीयते, वयं च अपरः इति यथा प्रयुज्यते। नाम अयं च परः अपरः इति व्यवहारः कुत्रचित् कालव्यत्यासम् अङ्गीकृत्य वक्तुं शक्यते, कुत्रचित् देशव्यत्यासम् अङ्गीकृत्य वक्तुं शक्यते। यथा ज्येष्ठे कालकृतं परत्वमस्ति, सः अस्माकम् अपेक्षया काले सः ज्येष्ठः परः अस्ति इति सः तत्र ज्येष्ठे यत् परत्वं तत् कालकृतमस्ति। अमेरिकादेशे विद्यमानस्य परत्वं तावत् कालकृतं नास्ति, किन्तु देशकृतं परत्वमस्ति इति। यः देशे परः सः तत्र परत्वं, यत्र देशकृतम् अपरत्वमस्ति तत्र अपरत्वम् इति रीत्या परत्वापरत्वे विवक्षणीये। अनन्तरं गुरुत्वं, वैट्, द्रवत्वं नाम द्रवपदार्थे विद्यमानः लिक्विड् इति यत् उच्यते तत्र असाधारणो धर्मः भवति, इदं द्रवत्वम् इति। अनन्तरं स्नेहः नाम पिण्डीभावकरणार्थं लड्डु यस्माभिः क्रियते
लड्डु कर्तव्यं चेत् किम् अपेक्षितं बून्दी अपेक्षितं बून्दी तथैव लड्डु भवति वा एवं गोलकरूपेण भवति वा चेत् न भवति तत्र किं स्थापनीयं घृतं स्थापनीयं घृतेन मिश्रणे सति किं भवति लड्डु आगच्छति तर्हि पूर्वं यत् पृथिवीरूपं बून्दी आसीत् तेन लड्डु निर्माणं नैव जातम् इदानीं तत्र घृतं जलसम्बन्धः किञ्चित् भवति चेत् तर्हि लड्डु निर्माणं जातं तर्हि जले एव कश्चन धर्मः अस्ति गुणभूतः तस्य स्नेहः बाण्डिङ्ग् इत्युच्यते खलु आङ्ग्लभाषायां तदेव तत् अत्र स्वीक्रियते अस्माभिः अनन्तरं शब्दः नाम तत्र कश्चन गुणः अस्माभिः वर्णः ध्वनिः इत्यादिकः सः ग्राह्यः बुद्धिः नाम ज्ञानं सुखं भवद्भिः ज्ञायते दुःखं ज्ञायते इच्छा डिसैर् द्वेषः कोपादिकं प्रयत्नः आत्मनिष्ठः प्रवृत्तिः प्रेरणा इत्यादिकं सर्वं प्रयत्नशब्देन गृह्यते धर्मः पुण्यः अधर्मः पापः संस्कारः इति एते 24 गुणाः अत्र न्यायशास्त्रे प्रतिपादिताः एतेषां क्रमशः विवरणम् अग्रे दीयते एव अत्र आदौ स्थालीपुलाकन्यायेन किञ्चित् प्रतिपादितम् अनन्तरम् उत्क्षेपणापक्षेपण आकुञ्चन प्रसारण गमनानि पञ्चकर्माणि इति पञ्चकर्मणां नामानि प्रतिपादितानि अत्र उत्क्षेपणम् अपक्षेपणम् आकुञ्चनं प्रसारणं गमनम् इति पञ्चकर्मणां नाम भवति उत्क्षेपणं नाम ऊर्ध्वदेश गमनम् अपक्षेपणम् अधोदेश गमनम् आकुञ्चनं नाम शरीरस्य एवमस्ति चेत् एवं करणं प्रसारणम् एवमस्ति चेत् तस्य एवं करणं विप्रकर्षीकरणम् एवं शरीरस्य संक्षेपकरणम् इति रीत्या तत्र विवरणम् अग्रे आगमिष्यति तर्कसङ्ग्रहे एव अनन्तरं गमनं नाम चलनं धावनम् इदं सर्वम् अत्र गमने अन्तर्भवति इति आहत्य पञ्चकर्माणि कर्म नाम क्रिया तत्र न्यायशास्त्रे प्रतिपादिता वर्तते अनन्तरं परम् अपरं चेति द्विविधं सामान्यं परम् अपरं चेति द्विविधं सामान्यं सामान्यं नाम जातिः जातौ धर्म द्वैविध्यं दृश्यते पराजातिः अपराजातिः का पराजातिः का अपराजातिः इति चेत् या जातिः अधिकदेशे भवति सा पराजातिः या जातिः अल्पदेशे भवति सा अपराजातिः उदाहरणार्थं पश्यामः मनुष्यः नाम के स्त्री पुंभेदेन मनुष्यः द्विविधः भवति इति उच्यते तर्हि मनुष्यः नाम स्त्री अपि भवति पुरुषोऽपि भवति तर्हि मनुष्यत्वम् इति धर्मः कुत्र भवति स्त्रियां भवति पुरुषेऽपि भवति तर्हि मनुष्यत्वम् इति धर्मः स्त्रियामपि अस्ति पुरुषेऽपि अस्ति परन्तु पुरुषत्वं स्त्रीत्वम् इति धर्मद्वयं कुत्र भवति स्त्रीत्वं स्त्रियामेव भवति पुरुषत्वं पुंसि एव भवति इदानीं वयं पश्यामश्चेत् मनुष्यत्वम् इति धर्मः पदार्थद्वयेपि अस्ति पुरुषेपि अस्ति स्त्रियामपि अस्ति परन्तु स्त्रीत्वम् इति धर्मः स्त्रियामेव भवति पुरुषत्वम् इति धर्मः पुरुषे एव भवति अतः मनुष्यत्वापेक्षया न्यूनदेशे अस्ति स्त्रीत्वं पुरुषत्वं च मनुष्यत्वम् उभयत्रापि अस्ति इति अधिकदेशे अस्ति इति मनुष्यत्वम् अनयोरपेक्षया पराजातिः भवति मनुष्यत्वापेक्षया पुरुषत्वं स्त्रीत्वं च अपराजातिर्भवति इयमेव अपराजातिः अत्र कस्यचित् परापि भवितुमर्हति इति जातिः द्विविधा परा अपरा चेति इति अल्पदेशवृत्तित्वात् परा न्यूनदेशवृत्तित्वात् अपरा इत्येव परापरत्व व्यवहारः जातौ अत्र न्यायदेशे न्यायशास्त्रे निर्दिष्टः वर्तते अनन्तरम् अग्रिमः पदार्थः भवति विशेषपदार्थः द्रव्यगुणकर्म सामान्य विशेष इति विशेषः नाम कः इति चेत् लोके बहवः जनाः सन्ति बहवः पर्वताः सन्ति सर्वं बहुत्वविशिष्टमेव अस्ति कथं बहुत्वविशिष्टं भवति सर्वम् एकं भवितुं नार्हति वा
इति जिज्ञासा सर्वेषां भवति खलु। सर्वम् एकं कुतो न भवति? तर्हि एकम् एक्साम्पल् पश्यामः। इदानीं द्वौ स्तः, रामः कृष्णश्च इति। रामः कृष्णः उभावपि एकः भवितुमर्हति वा इति चेत् न इति अस्माभिः सामान्यतः उच्यते। कुतः? रामस्य यत् शरीरमस्ति, अवयवः स एव अवयवः कृष्णशरीरे नास्ति। रामस्य यः अवयवः अस्ति स एव अवयवः कृष्णस्य नास्ति इति कृत्वा रामस्य अवयवत्वात् तत् शरीरं रामशरीरम् इत्युच्यते। तादृश अवयवाभावात् कृष्णे रामः शब्दप्रयोगः न क्रियते। अतः रामस्य कृष्णात् भेदः कथं जातः इति चेत् तद् अवयवभेदात्। रामस्य यः अवयवः सः अन्यः, कृष्णस्य अवयवः अन्यः इति कृत्वा रामः अन्यः, कृष्णः अन्यः इति ज्ञातम्। अस्तु, रामस्य हस्तद्वयमस्ति खलु। रामः इति एकः एव, रामस्य शरीरमस्ति, शरीरे हस्तद्वयमस्ति। अयमस्तः अयमस्तश्च एकः भवति वा चेन्न। अत्र अङ्गुलीयकं भिन्नम्, अत्र अङ्गुलीयकं भिन्नमस्ति। तर्हि इदं द्वयम् एकं भवितुं नार्हति। कुतः? हस्तस्य अवयवः अङ्गुलीयकादिरूपः अन्यः, अस्य अङ्गुलीयकादिरूपः अवयवः अन्यः। तर्हि कस्यचित् पदार्थस्य अन्यपदार्थेन सह भेदः कदा भवति? यदा तदीय अवयवस्य भेदः भवति तदानीमेव इति वक्तव्यम्। तर्हि अन्ततो गत्वा एवं रूपेण क्रमेण अधः गच्छामश्चेत् कुत्र पर्यवसानं भवति? परमाणु पर्यवसानं भवति। तर्हि परमाणुद्वयं तिष्ठति। अयं परमाणुः सत्परमाणु भिन्नः इति वक्तव्यम्। तर्हि कथं वक्तुं शक्यते? परमाणु कश्चन अवयवः भवति चेत् अयम् अवयवः अत्र नास्ति, तर्हि अयं परमाणुः एतत् परमाणु भिन्नः इति वक्तुं शक्यते। परन्तु कथमपि वक्तुं न शक्यते एवं। कुतः? परमाणु अवयव एव नास्ति इति कृत्वा अत्र अयं परमाणुः एतत् परमाणु भिन्नः इति कदापि भवितुं नार्हति। तर्हि परमाणुद्वयभेदः न भवति चेत् तदुपरि अपि भेदः नैव सिद्ध्यति। अतः कथं लोके एवं प्रयोगाः दृश्यन्ते इति प्रश्नस्य समाधानाय न्यायशास्त्रे एवं वैशेषिकशास्त्रे च परिकल्पितः कश्चन अपूर्वः पदार्थः भवति विशेषः इति। इमे विशेषाः नित्यद्रव्ये एव विद्यमानाः अनन्ताः भवन्ति इति वदति तर्कसङ्ग्रहकारः। नित्यद्रव्यवृत्तयः विशेषास्तु अनन्ताः। अनन्ताः नाम अनन्तत्वसङ्ख्याविशिष्टः इति अर्थः। अनन्तरं षष्ठः पदार्थः भवति समवायः इति पदार्थः। समवायस्तु एक एव। समवायः नाम नित्यसम्बन्धः। मम हस्तः अस्ति, अस्मिन् हस्ते ब्रौन् कलर् इति चिन्तितां कलर् अस्ति। मम हस्तात् अस्य कलर् इत्यस्य सामान्य इति रूपस्य मात्र कलरं रूपस्य निष्कासनं भवितुमर्हति वा? नाम हस्तः तथैव तिष्ठतु, रूपमात्रं बहिर्निष्कासयामि इति भवति वा? न भवति। एवं अहं गच्छामि चेत् अहम् एकत्र तिष्ठामि, गमनमात्रम् एवं चलति वा? नैव चलति। तर्हि पदार्थद्वयोर्मध्ये कश्चन नित्यः सम्बन्धः भवति। स च सम्बन्धः समवायः इत्युच्यते। नाम तस्य पार्थक्यं कर्तुं न शक्यते। तदर्थं कश्चन सम्बन्धः स्वीक्रियते, सः एव सम्बन्धः समवायः इति उच्यते। तस्मात् सप्त पदार्थेषु षट् पदार्थाः द्रव्यम् आरभ्य समवायपर्यन्तः निरूपिताः। अनन्तरम् अन्तिमः पदार्थः भवति अभावः। अभावः नाम कः इति ह्यः एव अस्माभिः किञ्चित् दृष्टं। नास्तीति प्रतीतिविषयः पदार्थः अभावः। स च अभावः चतुर्विधः। प्रागभावः, प्रध्वंसाभावः,
अत्यन्ताभावः अन्योन्याभावः इति। प्राक् अभावः पूर्वं नास्ति। अद्य कस्यचित् पुरुषस्य उत्पत्तिर्भवति चेत् सः इतः पूर्वं नास्ति खलु, अतः पूर्वं नास्ति, इतः परं भविष्यति इति भविष्यति इति प्रतीतिविषयः अभावः प्रागभावः इति उच्यते। प्रध्वंसाभावः नाम सर्वैः ज्ञायते, अरे भो नष्टः, भो नष्टः, नाशः, नाशः इति अस्माभिः लोके प्रयुज्यते, भो सर्वं नष्टं, धनस्य नाशः जातः इति उच्यते। विद्यमानस्य नाशः इतः परम् अनुपलब्धिः भवति, तदेव प्रध्वंसाभावः इत्युच्यते। अत्यन्ताभावः, अत्यन्ताभावः नाम इदम् अत्र नास्ति, अत्र इदं नास्ति इति एवं रीत्या प्रतीतौ विषयः यः अभावः भवति सः अभावः। उदाहरणार्थं वदामि, रक्तघटे नीलरूपं नास्ति, रक्तघटे नीलरूपं नास्ति, पटे घटत्वं नास्ति, घटे पटत्वं नास्ति इति एवं रीत्या नास्ति नास्ति इति एवं रीत्या यत्र उल्लेखः भवति तत्र विषयः भवति अयम् अत्यन्ताभावः। अन्तिमः भवति अन्योन्याभावः, अन्योन्यम् अभावः, परस्परम् अभावः। नाम मम स्वरूपम् अत्र न भवति, तत् स्वरूपं मयि न भवति। कथमिति चेत् घटः पटः न भवति, घटः पटे भवति, पटः घटे भवितुमर्हति, परन्तु पटः घटः भवति वा न। पटस्वरूपम् अन्यत्, घटस्वरूपम् अन्यत्। लोके प्रयुज्यते पटः घटो न इति, न इति प्रतीतिविषयः भवति अन्योन्यभावः। तमिळ् भाषायां वक्तव्यं चेत् तमिळ् भाषायाम् अस्माभिः उच्यते अल्ल इति, घटं पटम् अल्ल इति उच्यते। अत्यन्ताभावश्चेत् घटत्तिल् पटम् इल्लै इति उच्यते। इल्लै इति शब्दप्रयोगः क्रियते चेत् तत्र अत्यन्ताभावः, अल्ल इति प्रयोगः क्रियते चेत् अन्योन्याभावः विषयः इति एवं तत्र विभागः अस्माभिः द्रष्टव्यः इति। एतावता सप्तपदार्थानां विभागः अस्माभिः दृष्टः। इतः परं प्रत्येकद्रव्यस्य लक्षणं, विभागः, परीक्षणं च तर्कसङ्ग्रह न्यायबोधिन्यनुसारं पश्यामः। तत्र प्रथमं द्रव्यं भवति पृथिवी इति द्रव्यं। तत्र लक्षणवाक्यं पठामि। तत्र गन्धवती पृथिवी इति, गन्धवती पृथिवी इति इदं च वाक्यं लक्षणवाक्यम् इत्युच्यते। लक्षणं नाम असाधारणो धर्मः, यस्य वस्तुनः योऽसौ धर्मः असाधारणः भवति स एव धर्मः तस्य वस्तुनः लक्षणम् इत्युच्यते। उदाहरणार्थं मनुष्यस्य मनुष्यत्वम् इति धर्मः, मनुष्यस्य मनुष्यत्वम् इति धर्मः असाधारणः। कुतः मनुष्यत्वम् इति धर्मः मनुष्ये एव भवति, न तु राक्षसे, न वा अन्यत्र जन्तुषु। अतः मनुष्यत्वम् इति मनुष्यस्यैव असाधारणो धर्मः इति कृत्वा स च धर्मः तस्य लक्षणं भवति इति स्वीक्रियते। तद्वत् प्रकृते लक्षणं किं? पृथिव्याः लक्षणं किम् इति चेत् गन्धवत्वं, नाम यस्मिन् वस्तुनि गन्धः भवति तद्वस्तु पृथिवी इत्युच्यते। तर्हि अस्माकं शरीरं सर्वं पृथिवीशरीरं, कुतः गन्धः उपलभ्यते खलु, अतः इदं शरीरं पृथिवीशरीरम् इत्युच्यते। अत्र गन्धवती इति स्त्रीलिङ्गप्रयोगः। गन्धशब्दात् मतु प्रत्ययः वति प्रत्ययः भवतु, तेन अर्थस्तावत् अधिकरणम् इत्यर्थे प्रयुज्यमानः अयं प्रत्ययः। तत्र स्त्रीलिङ्गविवक्षायां गन्धवती इति भवति। गन्धवती पृथिवी नाम गन्धाधिकरणं भवति पृथिवी इति अर्थः। पृथिवी गन्धस्य अधिकरणं भवति इति अर्थः। केन सम्बन्धेन? गन्धः गुणः, पृथिवी द्रव्यं, द्रव्यगुणयोः सम्बन्धः समवायसम्बन्धः। द्रव्यात् गुणस्य निस्सारणं कर्तुं न शक्यते। द्रव्यं तथैव तिष्ठति चेत्
तत्रैव गुणः तिष्ठति द्रव्यं विहाय गुणः कुत्रापि न तिष्ठति बहिः अतः गुणादिषु गुणः नाङ्गीक्रियते द्रव्ये एव अङ्गीक्रियते अतः अन्यथा गुणादिषु अङ्गीक्रियते चेत् रक्तरूपं श्वेतरूपम् अस्ति भो इति प्रयोगः स्यात् अतः तथा नाङ्गीक्रियते किन्तु द्रव्ये एव गुणः भवति अतः गन्धः इति गुणः यस्मिन् द्रव्ये भवति तत् द्रव्यं पृथिवी इति अस्माभिः वक्तुं शक्यते इति पृथिव्याः लक्षणं डेफिनेशन् अस्माभिः दत्तमस्ति अतः गन्धवत्वं पृथिव्याः लक्षणम् अत्र न्यायशास्त्रे किञ्चित् शार्ट्कट् अस्ति कथमिति चेत् यत्र यत्र लक्षणं वक्तव्यं तत्र सर्वत्र पुस्तके कथं दृश्यते प्रथमा विभक्तिर्दृश्यते गन्धवती पृथिवी इति वाक्यस्वरूपं दृश्यते अत्र लक्षणं कथम् अस्माभिः स्वीकर्तव्यमिति चेत् पृथिव्याः इति षष्ठी स्थापनीयं गन्धवत्वम् इति त्वं स्थापनीयं तर्हि पृथिव्याः गन्धवत्वं लक्षणम् इति उच्यते चेत् गन्धवत्वं नाम गन्ध एव लक्षणं गन्धवत् सद्वत्वं तदेव गन्धवत्वं गन्ध एव भवति अतः पृथिव्याः गन्धवत्वं गन्ध एव लक्षणम् इति सम्पन्नम् इयं च पृथिवी कतिधा इति शङ्का तत्र वदति तर्कसङ्ग्रहकारः सा द्विविधा नित्या अनित्या च नित्या परमाणुरूपा अनित्या कार्यरूपा इति इयं पृथिवी द्विविधा नित्या भवति अनित्या भवति नित्या नाम यस्याः पृथिव्याः उत्पत्तिर्न भवति नाशोऽपि न भवति सा पृथिवी नित्या पृथिवी इत्युच्यते तादृशी पृथिवी लोके अस्ति वा कस्याः उत्पत्तिर्नास्ति तस्याः नाशोऽपि नास्ति चेत् अस्ति एव परमाणुरूपा पृथिवी पृथिवी परमाणवः ये भवन्ति ते नित्याः भवन्ति अनित्याः का भवन्ति चेत् ये उत्पन्नाः द्व्यणुकादयः इदानीं न्यायशास्त्रे अटामिक् थियरी इति कश्चन थियरी अस्ति किं परमाणुद्वयमस्ति परमाणुद्वयस्य मेलनं भवति चेत् एकं वस्तु मालिक्यूल् रूपेण किञ्चित् उत्पद्यते तस्य नाम द्व्यणुकमिति नाम त्रीणि द्व्यणुकानि मेलनं कुर्वन्ति चेत् तस्मात् एकं त्रिणुकमिति आगच्छति किञ्चित् बृहत् एवं रीत्या चत्वारि त्रिणुकानि मिलन्ति चेत् तस्मात् चतुरणकम् एवं क्रमेण पर्वतपर्यन्तं पृथिव्याः उत्पत्तिर्भवति इति काचन प्रक्रिया अत्र विहिता अस्ति इदं तु सृष्टिप्रक्रिया इति रीत्या अग्रे आगमिष्यति इति मन्ये अस्तु तर्हि द्व्यणुकम् इति प्रथमः पदार्थः परमाणुः तस्मात् उत्पन्नः पदार्थः द्व्यणुकम् इति न द्वि अणुकम् अणुद्वयं मिलित्वा द्व्यणुकम् इति उच्यते अनन्तरं त्रि अणुकं त्रणुकम् अनन्तरं चतुरणुकम् इति क्रमेण उत्पत्तिर्भवति सृष्टिः भवति तत्र परमाणुः नित्यः भवति तदनन्तरं सर्वम् अनित्यं भवति उत्पन्नत्वात् यस्य उत्पत्तिरस्ति सः अनित्य एव इतः पूर्वं नास्ति खलु इदानीमेव खलु उत्पद्यते अतः पृथिवी द्विविधा नित्या अनित्या चेत् नित्या परमाणुपृथिवी अनित्या कार्यपृथिवी द्व्यणुकादिपृथिवी सर्वा अनित्या इदानीं या पृथिवी अनित्या भवति सा पुनः त्रिविधा भवति इति वदति पुनस्त्रिविधा शरीरेन्द्रिय विषयभेदात् शरीरम् अस्मदादीनाम् इन्द्रियं गन्धग्राहकं घ्राणं नासाग्रवर्ति विषयः मृत्पाषाणादिः इति नाम अस्मदादि पृथिवी अनित्या पृथिवी त्रिविधा शरीरम् इन्द्रियं विषयः इति भेदात् शरीरं नाम अस्माकं शरीरं गन्धवत् शरीरं यस्मिन् शरीरे गन्धः भवति तत् शरीरं पृथिवी शरीरं पार्थिवशरीरम् इत्युच्यते यस्मिन् इन्द्रिये गन्धः भवति तदिन्द्रियं किं पार्थिवे इन्द्रियम् उच्यते किं तदिन्द्रियं घ्राणेन्द्रियं घ्राणः नाम इन्द्रियस्य नाम नासिका इति इन्द्रियस्य नाम नास्ति घ्राणम् इति नाम तत्र घ्राणम् इति इन्द्रियं कुत्र भवति चेत्
अत्र नासाग्रवर्ति नासाग्रे नवमौक्तिकम् इति उक्तं खलु अतः नासायाः अग्रभागः अयं भवति तत्र मौक्तिकं तत्र अस्ति अत्र वर्ति अस्ति नासाग्रे अस्ति अत्र कश्चन विद्यमानः भागः एव घ्राणेन्द्रियम् इत्युच्यते विषयः नाम यः इन्द्रियं न भवति यः शरीरं न भवति सः विषयः इत्युच्यते सः मृत् पाषाणं पुस्तकं लेखनी इत्यादिकं सर्वम् इदं भवति विषयः पृथिवी भवति इति पृथिव्याः त्रैविध्यं सम्पन्नम् इतः परं न्यायबोधिनी गन्धवती इति गन्धवत्वं पृथिव्याः लक्षणं लक्ष्या पृथिवी पृथिवीत्वं लक्षितावच्छेदकं यत् धर्मावच्छिन्नं लक्ष्यं सः धर्मः लक्षितावच्छेदकः यो धर्मः यस्य अवच्छेदकः सः तद्धर्मावच्छिन्नः तथा च लक्षितावच्छेदकं पृथिवीत्वं चेत् लक्ष्यता पृथिवीत्वावच्छिन्ना गन्धसमानाधिकरण द्रव्यत्व व्याप्य जातिमत्वं पृथिव्याः लक्षणम् इति न्यायबोधिनी वाक्यमस्ति अत्र लक्षणं प्रतिपादयति आचार्यः गन्धवत्वं पृथिव्याः लक्षणम् इति अत्र कश्चन न्यायविचारः कर्तव्यः न्यायशास्त्रे अवच्छेदकशब्दः बहुत्र प्रयुज्यते तस्य अयमेव अर्थः इति कुत्रापि वक्तुं न शक्यते किञ्चित् वक्तुं शक्यते इदानीं भवन्तः गृहे भवन्ति चेत् कुत्रचित् सर्वं गृहं व्याप्य तिष्ठन्ति वा नैव तर्हि गृहे कुत्र भवन्ति कुत्रचित् कोणे रूम् मध्ये भवन्ति तर्हि इदानीं मया प्रश्नः क्रियते भवान् कुत्र अस्ति रूम् मध्ये अस्ति इति वदति वा गृहे अस्ति इति वदति वा गृहे अस्ति इति खलु वदन्ति तर्हि इदं ज्ञात्वा भवन्तः पुनः किं वदन्ति गृहे रूम् मध्ये वसामि इति वदन्ति कश्चन पुरुषः उभयत्र कथं स्थातुं शक्नोति इति चेत् तत्र समाधानम् अस्माभिः किम् उच्यते इति चेत् न्यायशास्त्ररीत्या रूम् स्पेसिफिक् प्लेस् अस्ति गृहे एव अस्मि परन्तु गृहे एव कुत्र इति स्पेसिफिकेशन् करोति तद् रूम् अतः रूम् अवच्छेदन रूम् नाम किञ्चित् क्षन्तव्य अवगमनाय आङ्ग्लभाषा प्रयुज्यते रूम् नाम प्रकोष्ठं प्रकोष्ठावच्छेदेन गृहे अस्मि इति वक्तव्यं तर्हि प्रकोष्ठम् अवच्छेदकं स्पेसिफिकेशन् करोति तर्हि यः भागः स्पेसिफिकेशन् करोति सः भागः अवच्छेदकः इति उच्यते तेन स्पेसिफैड् यद् भवति तद् अवच्छिन्नम् इत्युच्यते तर्हि अवच्छिन्नः कः अहमेव खलु अस्मि रूम् प्रदेशावच्छेदेन अहम् अस्मि गृहे अस्मि अतः अवच्छेदक अवच्छिन्नभागः लोके एतादृशं प्रयुज्यते अन्यत्रापि प्रयुज्यते अवच्छेदकं नाम धर्मः सद्विशिष्टः अवच्छिन्नः इत्यादिकं वक्तुं शक्यते अत्र लक्षणकथनावसरे इदम् अवश्यं वक्तव्यम् इति एते वदन्ति लक्ष्य यस्य लक्षणमुच्यते तत् लक्ष्यम् इदानीं पृथिव्याः लक्षणम् अस्माभिः पठ्यते तर्हि कस्य लक्षणं पठ्यते पृथिव्याः लक्षणं पठ्यते तर्हि अस्य लक्षणस्य लक्ष्यं किं पृथिवी तर्हि लक्ष्या स्त्रीलिङ्गे पृथिवी लक्ष्या पृथिवी लक्षणं गन्धवत्वम् इति स्थितिरस्ति अत्र लक्षितावच्छेदकं नाम किम् इति वदति आचार्यः यतोहि अग्रे एतादृशपरिष्कारः स्वयम् आगच्छति लक्षणस्य लक्षणं किं वाट् इस् द डेफिनेशन् फार् द डेफिनेशन् इति कश्चन विचारः अग्रे करोति तदुपयोगाय इदं सर्वम् इदानीम् उच्यते लक्षितावच्छेदकं नाम किम् इति चेत् लक्ष्ये विद्यमानः धर्मः नाम यत् धर्मावच्छिन्नं लक्ष्यं भवति सः धर्मः यत् धर्मावच्छिन्नं यत् धर्मविशिष्टम् इति अर्थः
यत् धर्माश्रयः यत् धर्मविशिष्टं भवति लक्ष्यं स च धर्मः लक्ष्यतावच्छेदकः। इदानीं पृथिव्यां कः धर्मः भवति? पृथिवीत्वमिति भवति। तर्हि पृथिवीत्वविशिष्टः भवति पृथिवी इति उच्यते खलु। तर्हि पृथिवी लक्ष्यं गन्धवत्वमिति लक्षणस्य लक्ष्यं भवति पृथिवी। इयं पृथिवी केवलपृथिवी वा न, पृथिवीत्वविशिष्टा पृथिवी। पृथिवीत्वमिति धर्म आश्रयवती आश्रयीभूता एव पृथिवी गृह्यते। अतः यत् धर्म पृथिवीत्वधर्म विशिष्टं लक्ष्यं पृथिवी भवति चेत् स च धर्मः पृथिवीत्वमिति धर्मः लक्ष्यतावच्छेदकः भवति। लक्ष्ये पृथिव्यां विद्यमानः धर्मः स पृथिवीत्वरूपः सः धर्मः लक्ष्यतावच्छेदकः भवति। अयं च धर्मः सर्वदा तिष्ठति। तर्हि लक्ष्यतावच्छेदकधर्मः ग्राह्यश्चेत् सर्वदा तत्र विद्यमानः धर्मः एव ग्राह्यः, न तु अन्यः धर्मः। अस्तु, अवच्छिन्नः अवच्छिन्नः इत्युच्यते खलु। यस्य कः अर्थः चेत् यः धर्मः यस्य अवच्छेदकः सः सदा अवच्छिन्नः इत्युच्यते। इदानीं पृथिव्यां विद्यमानः धर्मः पृथिव्याः अवच्छेदकः लक्ष्यस्य अवच्छेदकः इत्युक्तं। तर्हि पृथिव्यां विद्यमानः धर्मः कः? पृथिवीत्वं। तर्हि लक्ष्ये पृथिव्यां विद्यमानः धर्मः पृथिवीत्वं लक्ष्ये तावच्छेदकः इत्युक्तं खलु। तर्हि अयं पृथिवीत्वम् इति धर्मः कस्य भवति? लक्ष्यस्य खलु। तर्हि लक्ष्यः एतद् धर्म अवच्छिन्नः भवति। अयं च धर्मः तस्य अवच्छेदकः। एतद् धर्म अवच्छिन्नः सः पृथिवी। लक्ष्यं धर्मावच्छिन्नं भवति, लक्ष्यतावच्छेदकः लक्ष्यस्य अवच्छेदकः धर्मः भवति इति स्थितिरस्ति। तर्हि एतावता लक्ष्यतावच्छेदको नाम लक्ष्ये वृत्तिधर्मः इति ज्ञातम्। असाधारणो धर्मः। लक्ष्यतावच्छेदक अवच्छिन्नो नाम लक्ष्यतावच्छेदक विशिष्टः पदार्थः लक्ष्यतावच्छेदक अवच्छिन्नः इति ज्ञातम्। परन्तु अत्रापि कश्चन विचारः कर्तव्यः। मया पूर्वमेव उक्तम्, अवच्छेदकः नाम एतादृशमेव भवति इति वक्तुं न शक्यते, किञ्चित् भिन्नमपि भवितुमर्हति। तद्वदेव अवच्छिन्नम् इत्यस्यापि अन्यः अर्थः भवितुमर्हति इति उक्तं खलु। तदेव अत्र प्रतिपादयामि। इदानीं भगवान् मन्दिरे अस्ति। विष्णु 800 दिव्यदेशानि सन्ति खलु। भारतदेशे 108 दिव्यदेशங்கள் अस्ति खलु। तर्हि एकैकस्मिन् मन्दिरे भगवतः एकैकं नाम अस्ति। तर्हि कति नारायणः अस्ति? इदानीं कति नारायणः अस्ति? 800 नारायणाः सन्ति वा? एक एव नारायणः खलु अस्ति। तर्हि एक एव नारायणश्चेत् कथं भिन्नं भिन्नं नाम आगतं? तस्यैव लोके एक एव नारायणस्य एक एव नारायणः इति वक्तव्यं। भिन्न भिन्न नाम कथम् आगतं? तस्य कथम् आगच्छति इति चेत् नारायणः भिन्नश्चेदेव आगच्छति। तर्हि नारायणः भिन्नो वा इति चेत् नारायणो न भिन्नः। नारायणे विद्यमानः धर्मः भिन्नः भिन्नः जातः। नाम अर्चारूपेण आगच्छति सः भगवान् अर्चारूपेण। तर्हि अर्चावतारस्य यत् शरीरमस्ति, अर्चावतारस्य यत् शरीरमस्ति तत् भिन्नं भिन्नम् अस्ति इति कृत्वा अप्राकृतं शरीरम् अर्चावतारेषु स्वीक्रियते। तत्र तत् शरीरस्य भिन्नं भिन्नं नाम अस्ति इति कृत्वा तादृश अवस्थाविशिष्टः नारायणः एकः। अवस्था तु भिन्न भिन्न खलु। तर्हि अवस्था भिन्न भिन्ना अस्ति चेत् तादृश अवस्थाविशिष्टः नारायणस्तु एक एव। यथा उदाहरणार्थम् अत्यन्तम् उदाहरणार्थं वदामि। भवन्तः इदानीं गृहे वसन्ति, कस्यचित् पुत्रः भवति। तर्हि मातुः पुत्रः भवान्, भवत्पुत्रस्य भवान्स्तु पिता।
भवान् एव गृहे बहिर्गच्छति चेत्, गृहात् बहिर्गच्छति चेत्, बस् मध्ये गच्छति, तत्र पेसेञ्जर्, स्कूल् गच्छति चेत् तत्र छात्रः, कालेज् गच्छति प्रोफेसर् रूपेण गच्छति तत्र अध्यापकः, तर्हि एक एव पुरुषः अनेक नाम भाग् भवति। कथं भवति? पुरुषः भिन्नः भिन्नः जातो वा? न, पुरुषे कश्चन धर्मः तदानीम् उत्पद्यते, आगच्छति। गृहे भवति चेत् पितुः भवति चेत् पुत्रत्वम् आगच्छति, पुत्रः भवति चेत् सन्निरूपितं पितृत्वम् आगच्छति, विद्यालयं गच्छति चेत् तत्र छात्रत्वम् आगच्छति। परन्तु सर्वदा कश्चन धर्मः विद्यते चेत् मम नाम नरसिंहश्चेत् मयि नरसिंहत्वं सर्वदा तिष्ठति। यदा यदा बहिर्गच्छामि तत्र अन्य नाम आगच्छति चेत् तत्र अन्यः धर्मः आगतः इति ज्ञातव्यः भवति। तर्हि इदानीं पृथिव्याः कः धर्मः सर्वदा तिष्ठति? पृथिवीत्वं धर्मः सर्वदा तिष्ठति। यदा लक्षणम् उच्यते तदा एव खलु पृथिव्याः लक्ष्यमिति नाम आगच्छति। सर्वदा पृथिवी लक्ष्यं वा? यदा लक्षणम् उच्यते तदानीं पृथिवी लक्ष्या भवति। तर्हि लक्षणकथनकाले पृथिव्यां कश्चन धर्मः आगच्छति। कोऽसौ धर्मः? लक्ष्यत्वम् इति धर्मः, लक्ष्यत्वम् इति धर्मः। तर्हि पृथिव्याम् इदानीं धर्मद्वयम् आगतं। सर्वदा विद्यमानः एकः धर्मः पृथ्वीत्वरूपः, इदानीं लक्षणकथनवेलायां कश्चन धर्मः आगतः, लक्ष्यतारूपः धर्मः। तर्हि इदं धर्मद्वयं कुत्र अस्ति? इदानीं पृथिव्यामेव अस्ति। तर्हि अयं लक्ष्यता इति धर्मः पृथिव्याम् अस्ति। एकत्र पृथिव्याम् अस्ति वा? सर्वासु पृथिव्याम् अस्ति वा? सर्वासु पृथिवीषु अस्ति वा? सर्वासु पृथिवीषु लक्षणम् उच्यते। एकस्याः पृथिव्याः लक्षणम् उच्यते वा? न। तर्हि सर्वासु पृथिवीषु इदं लक्ष्यता अस्ति इति कथं वक्तव्यम् इति चेत् पृथिवीत्वावच्छिन्ना लक्ष्यता इति उच्यते चेत् इयं लक्ष्यता सर्वत्र पृथिव्याम् अस्ति इति ज्ञायते। पृथिवीत्वावच्छिन्ना लक्ष्यता इति उच्यते चेत् इयं लक्ष्यता सर्वत्र पृथिव्याम् अस्ति इति अर्थः ज्ञायते। अतः लक्ष्यता कदाचित् आगच्छति, यदा लक्षणम् उच्यते तदानीम् आगच्छति धर्मः। तत्र सर्वदा विद्यमानः धर्मः पृथिवीत्वं। तर्हि अस्याः लक्ष्यतायाः अवच्छेदको धर्मः जातः पृथिवीत्वं। पृथिव्यां लक्ष्यता कदा आगता? पृथिवीत्वविशिष्टा चेद् आगता। तर्हि पृथिवीत्वावच्छिन्ना लक्ष्यता। तर्हि यः धर्मः पृथिवीत्वरूपधर्मः सः लक्ष्यतायाः अवच्छेदको जातः। तर्हि तद्धर्मावच्छिन्नः पृथिवीत्वावच्छिन्ना लक्ष्यता भवति इति कृत्वा लक्ष्यता अवच्छिन्ना जाता। अवगतं वा? इति एतासु विभागः कर्तव्यः। इदं किमर्थं वृथा उच्यते चेत् वैयर्थ्यं नास्ति। अग्रे स्वयमेव लक्षणस्य लक्षणं किं, वाट् इस् द डेफिनेशन् फार् द डेफिनेशन् इति प्रश्नः तत्र अग्रे आगच्छति। तदुक्त्वा तत्र अस्य भागस्य प्रयोजनं बहु अस्ति। अस्तु, एतावता गन्धवत्वं पृथिव्याः लक्षणम् इति स्थितं। पृथिवी लक्ष्यतावच्छेदकं पृथिवीत्वं, लक्षणं गन्धवत्वं वा इति स्थितिरस्ति। इदानीं प्रश्नः, गन्धवत्वं पृथिव्याः लक्षणं चेत् कश्चन दोषः भवति। कः दोषः इति चेत् लोके कश्चन घटः उत्पद्यते, उत्पत्ति अनन्तरं तत्र गुणादिकम् आगच्छति। उत्पत्तिकाले एव गुणादिकं नैव आगच्छति। यदि उत्पत्तिकाले एव गुणादिकम् आगच्छति चेत् तर्हि तादृशगुणं प्रति तादृशद्रव्यस्य कारणत्वेन न स्यात्। घटः उत्पद्यते, घटे विद्यमानस्य रूपस्य कारणं किं? घटः अपि कारणं। घटः नास्ति चेत् रूपं नैव तिष्ठति। तर्हि घटे रूपम् अस्ति चेत् तस्य कारणं घटः अपि कारणम् इति वक्तव्यं। तर्हि कारणं नाम किं? कार्यं प्रति नियमेन पूर्वक्षणे भवति चेत् तत् कारणम् इति वक्तव्यं। तर्हि घटरूपं प्रति घटः कारणम् इति वक्तव्यं चेत्
घटः घटरूपस्य अव्यवहितपूर्वक्षणे अवश्यं भवति इति वक्तव्यं। तर्हि घटः यदा उत्पद्यते तदानीं रूपसहितम् उत्पद्यते चेत् रूपस्य पूर्वक्षणे घटः नास्ति, तर्हि रूपं प्रति घटः कथं कारणं भवति? नैव भवितुमर्हति। अतः अस्माभिः किम् अङ्गीक्रियते? आदौ घटः उत्पद्यते, तद् अग्रिमक्षणे गुणादिकं तत्र आगच्छति इति स्वीक्रियते। तर्हि प्रथमक्षणे घटे कोऽपि गुणः नास्ति, कापि क्रिया नास्ति। तदर्थम् एकः न्यायः उच्यते, उत्पन्नं क्षणं द्रव्यम् अगुणम् अक्रियं च तिष्ठति। अस्य अर्थः उत्पत्तिकाले यत्किमपि द्रव्यं भवतु, यस्य द्रव्यस्य उत्पत्तिरस्ति तस्य उच्यते, नित्यस्य नोच्यते। यस्य द्रव्यस्य उत्पत्तिरस्ति तस्य द्रव्यस्य उत्पत्तिक्षणे गुणः न भवति, क्रिया च न भवति इति न्यायः। तर्हि गन्धः इति गुणः स च कः भो? गन्धः इति गुणः स च गुणः उत्पत्तिकालावच्छेदेन घटे नास्ति। घटः यदा उत्पद्यते तस्मिन् क्षणे नास्ति गन्धः इति गुणः। तर्हि घटः इति पृथिवी, तत्र गन्धस्य लक्षणं सर्वदा वक्तव्यं। तर्हि उत्पत्तिकाले नास्ति चेत् तस्मिन् घटे अव्याप्तिः खलु, लक्षणस्य दूषणक्षयमस्ति। अतिव्याप्तिः असम्भवश्चेति। अव्याप्तिर्नाम यत् लक्षणमिति भवता उच्यते तत् सम्पूर्णलक्ष्ये न भवति, क्वचित् भवति क्वचित् न भवति। भो म्यूट् करोतु भो। कः भाषणं करोति? स्वामिनः एकनिमिषः, अहं म्यूट् आल् करिष्यामि। पुनः श्रूयते। इदानीं पश्यन्तु, इदानीं पुनः श्रूयते। ओके। तर्हि गन्धः इति गुणः उत्पत्तिकालावच्छेदेन इति तथा प्रयोगः क्रियते, तथा क्लेशः इति नास्ति। उत्पत्तिकाले घटे न भवति इत्यर्थः। मया उक्तं खलु, स्पेसिफिकेशन् क्रियते इति उक्तं खलु। अवच्छेदन इत्युक्ते प्रकोष्ठावच्छेदेन गृहे अस्ति इति, तद्वत् उत्पत्तिकालावच्छेदेन तस्मिन्नेव घटे न भवति, गन्धः न भवति। अतः उत्पत्तिकालावच्छेदेन घटे गन्धः नास्ति चेत् तस्मिन् घटे गन्धः नास्ति इति अव्याप्तिर्भवति। अव्याप्ति लक्षणस्य दूषणक्षयमस्ति। नाम यत् वस्तु लक्षणमिति भवता प्रतिपादनीयं तस्मिन् वस्तुनि एते दोषाः न भवेयुः। के दोषाः? अव्याप्तिः, अतिव्याप्तिः, असम्भवः इति इमे दोषाः तस्मिन् धर्मे न भवति चेत् स च धर्मः लक्षणम् इति वक्तुं शक्यते इति तस्य विचारः स्वयमेव अग्रे वायुनिरूपणावसरे सम्यक् प्रतिपादयति। अतः तत्र गच्छामः। प्रकृते अव्याप्तिं मात्रं प्रतिपादयामि, यतोहि अत्र आवश्यकता अस्ति। अव्याप्तिः नाम लक्ष्य एकदेश आवृत्तित्वं। लक्ष्ये एकदेशे एकस्मिन् लक्ष्ये आवृत्तिः न वर्तते चेत् स च धर्मः लक्ष्यो न भवति, लक्ष्यतावच्छेद लक्षणं न भवति। नाम लक्षणं नाम कथं भवेयमिति चेत् सर्वेषु लक्ष्येषु भवेयं, लक्ष्य अतिरिक्ते कुत्रापि न भवेयं। तादृशो धर्मः एव लक्षणमित्युच्यते। इदानीं पृथिव्याः लक्षणं गन्धवत्वमिति उच्यते खलु। तर्हि गन्धवत्वमिति लक्षणं सर्वत्र कः?
आचार्य कृपया म्यूट् कुर्वन्तु। तत्र लक्षणम् उच्यते चेत् सर्वत्र पृथिव्याम् इदं लक्षणं भवेत्। एकत्र पृथिव्यां घटे एव अस्ति, पटे नास्ति, मम शरीरे अस्ति, भवच्छरीरे नास्ति इति न वक्तव्यं। सर्वत्र अपेक्षितं। वेण्डयग्राम् पश्यामश्चेत् तत्र एवं सर्कल् कृत्वा सम्पूर्णं स्थापयति खलु, तद्वत् भवेयम्। एकत्रैव भवति, अन्यत्र न भवति इति न, तथा अस्माभिः द्रष्टव्यम्। तर्हि यः धर्मः एकत्रैव भवति, लक्ष्ये एकस्मिन्नेव लक्ष्ये भवति, अन्यस्मिन् लक्ष्ये न भवति चेत् सः धर्मः लक्षणं न भवति। कुतः? तत्र अव्याप्तिदोषः अस्ति। न व्याप्य वर्तते इति अव्याप्तिः। सम्पूर्णं नास्ति इत्यर्थः। सम्पूर्णं न तिष्ठति चेत् अव्याप्तिः इति भवति। अतः गन्धवत्वम् इति लक्षणम् इति लक्षणस्य अव्याप्तिदोषः। कुतः? सर्वत्र पृथिव्याम् इदं लक्षणं नास्ति, उत्पत्तिकालावच्छेद घटे नास्ति खलु, तर्हि अव्याप्तिदोषः लब्धः। सद्वारणाय येभिः समाधानम् उच्यते गन्धवत्वम् इति मात्रं न लक्षणम्, किन्तु गन्धसमानाधिकरण द्रव्यत्वव्याप्य जातिमत्वं पृथिव्याः लक्षणम् इति उक्तम्। अस्य विवरणम् एवं भवति। गन्धसमानाधिकरणा द्रव्यत्वव्याप्या या जातिः सद्वत्वं पृथिव्याः लक्षणं। समानाधिकरणा नाम वस्तुद्वयम् एकस्मिन्नेव अधिकरणे भवति चेत् एतत् समानाधिकरणम् इदम्, एतत् समानाधिकरणम् इदं भवति। एकाधिकरणवृत्ति इत्यर्थः। एकस्मिन्नेव अधिकरणे वर्तते इति चेत् समानाधिकरणं भवति। तर्हि गन्धसमानाधिकरणं नाम गन्धः यत्र भवति तत्र विद्यमाना काचित् जातिः, एवं सा जातिः द्रव्यत्व अपरा भवेत्, व्याप्या भवेत्। तादृशी जातिः यत्र भवति सैव पृथिवी इत्युच्यते। तादृशी जातिः का इति चेत् पृथिवीत्वमेव इति उच्यते। कथं? गन्धः कुत्र भवति? पृथिव्यामेव भवति, अतिरिक्ते कुत्रापि न भवति। अतः गन्धस्य अधिकरणं पृथिवी एव। गन्धाधिकरणे पृथिव्यां विद्यमाना जातिः, गन्धसमानाधिकरणा जातिः का भवति? पृथिवीत्वम् इति जातिः। यतोहि पृथिव्यां पृथिवीत्वमेव भवति, तर्हि गन्धाधिकरणे विद्यमाना जातिः पृथिवीत्वमिति जातिः। इयं पृथिवीत्वमिति जातिः द्रव्यत्वव्याप्या भवेत्। द्रव्यत्वं तावत् नवद्रव्येषु अस्ति, तर्हि तत् अधिकदेशे अस्ति। पृथिवीत्वं कुत्र भवति? केवलं पृथिव्यामेव अस्ति, न तु तद् अतिरिक्त अष्टद्रव्येषु। अतः पृथिवीत्वापेक्षा द्रव्यत्वं व्यापकजाति, पराजातिः, अधिकदेशे विद्यमाना। पृथिवीत्वजातिस्तावत् अपराजातिः, अल्पदेशे विद्यमाना इति कृत्वा द्रव्यत्वव्याप्या अल्प्या जातिः अपरा जातिः भवति पृथिवीजातिः। तर्हि गन्धसमानाधिकरणा द्रव्यत्वव्याप्या जातिः भवति पृथिवीत्वजातिः एव, न तु अन्या कापि जातिः। तद्वत्त्वं पृथिव्याम् अस्ति, पृथिवीत्वजातिमत्वं पृथिव्यां भवत्येव। अतः इदमेव लक्षणम् अस्माभिः द्रष्टव्यम् इति पृथिवीलक्षणविचारः सम्पन्नः। तत्र इतः परं तर्कसङ्ग्रहे एव विचारः भवति। न्यायबोधिन्यां किञ्चित् दूरं विचारः नास्ति। कुतः इति चेत् पृथिव्याः यादृशनिरूपणम् अस्माभिः कृतं तादृशमेव तत्रापि द्रष्टव्यम् इति तस्य अभिप्रायः। द्वितीयं द्रव्यं भवति जलम् इति द्रव्यं। तत्र तर्कसङ्ग्रहे इदमुक्तं पृथिव्यप् तेजो इति। अप् नाम आपः, नित्य स्त्रीलिङ्ग बहुवचनान्तशब्दः अप् शब्दः आपः इति रूपं भवति। शीतस्पर्शवत्यः आपः, आपः इति न बहुवचने स्त्रीलिङ्गे अस्ति इति कृत्वा शीतस्पर्शवत्यः इत्यपि बहुवचने स्त्रीलिङ्गे प्रयोगः कृतः। अग्रेपि एवमेव भवति। ताः द्विविधाः, नित्याः अनित्याश्च। नित्याः परमाणुरूपाः, अनित्याः कार्यरूपाः, पुनस्त्रिविधाः। शरीरेन्द्रियविषयभेदात् शरीरं वरुणलोके
इन्द्रियं रसग्राहकं रसनं जिह्वाग्रवर्ती विषयः सरित् समुद्राति इति जलनिरूपण भागः सर्गसंग्रहे अस्ति। अत्र शीतस्पर्शवत्यः आपः इति जलस्य लक्षणं। जलस्य डेफिनेशन् किम् इति चेत् कोल्ड् इत्येव उच्यते। नाम यत्र शीतस्पर्शः भवति, शीतस्पर्शः कोल्ड् स्पर्शः यत्र भवति तदेव जलम् इति अस्माभिः वक्तव्यम्। अतः शीतस्पर्शवत्वं जलस्य लक्षणं। मया पूर्वमेव उक्तं, यत्र प्रथमाद्वयमस्ति तत्र एकत्र षष्ठी योजयित्वा अन्यत्र त्वम् इति योजयित्वा चेत् लक्षणम् आगच्छति। तर्हि जलस्य किं लक्षणं? शीतस्पर्शवत्वं, कोल्ड्नेस्, तदेव शीतस्पर्शवत्वं जलस्य लक्षणम् इति जातम्। अत्रापि पूर्वोदये प्रश्नः, यत् जलम् इदानीम् उत्पद्यते तदनन्तरमेव खलु तत्र शीतस्पर्शः भवति। यतोहि उत्पन्नं द्रव्यं प्रथमक्षणे निर्गुणम् अक्रियञ्च तिष्ठति इति न्यायः अस्ति। तर्हि उत्पत्तिकाले तस्मिन् द्रव्ये कोऽपि गुणः न तिष्ठति, कापि क्रिया न तिष्ठति इति खलु स्थितिरस्ति। तर्हि प्रथमक्षणे तत्र कोऽपि गुणः नास्ति चेत् स्पर्शः इति गुणोऽपि न भवति। अस्माभिः स्पर्शः गुणः इति पूर्वं दृष्टं खलु। अतः स्पर्शः इति गुणः, शीतस्पर्शः इति गुणः प्रथमक्षणे जले न भवति चेत् तस्मिन् जले प्रथमक्षणावच्छिन्ने जले शीतस्पर्शवत्वम् इति लक्षणं नास्ति, अव्याप्तिः इति चेत् तत्र पूर्ववदेव समाधानम् अस्माभिः द्रष्टव्यम्। गन्धस्थले यथा पृथिवीस्थले यथा लक्षणम् अस्माभिः परिष्कृतं तद्वदेव अत्रापि वक्तव्यं। किमपि नास्ति तत्र किं कर्तव्यम् इति चेत् गन्धपदं सब्स्टिट्यूट् गन्धपदस्थाने जलपद शीतस्पर्शपदस्य सब्स्टिट्यूट् करणीयम्। शीतस्पर्शसमानाधिकरण द्रव्यत्वव्याप्य जातिमत्वं जलस्य लक्षणम् इति वक्तव्यं। तावदेव तत्र जलं लक्ष्यं, लक्ष्यता जलनिष्ठा, लक्ष्यतावच्छेदकं जलत्वं भवति। तत्र लक्षणं शीतस्पर्शसमानाधिकरण द्रव्यत्वव्याप्य जातिमत्वं। शीतस्पर्शः कुत्र भवति? जले एव भवति। तर्हि जले विद्यमाना जातिः जलत्वजातिः। तर्हि जलत्वजाति शीतस्पर्शसमानाधिकरण एकत्रैव अस्ति। जलत्वं जले अस्ति, अत्रैव शीतस्पर्शोऽपि अस्ति। तर्हि शीतस्पर्शसमानाधिकरण जलत्वजातिः एकत्रैव अस्ति उभयोऽपि इति जातं। तर्हि शीतस्पर्शसमानाधिकरण द्रव्यत्वव्याप्या जातिः। जलत्वं द्रव्यत्वव्याप्य जातिः खलु। द्रव्यत्वं नवद्रव्येषु भवति, जलत्वं जले एव भवति। अतः जलत्वं द्रव्यत्वं व्याप्य जातिः जाता। व्याप्य नाम अल्पदेशे अस्ति। अतः शीतस्पर्शसमानाधिकरण द्रव्यत्वव्याप्या जातिः जलत्वजातिरेव। सद्वत्वं कुत्र भवति? सर्वेषु जलेषु अस्ति। उत्पत्तिकालावच्छिन्ने जलेपि जलत्वमस्ति खलु। अतः जलत्वमस्ति इति कृत्वा सर्वत्र समन्वयः, न कोऽपि दोषः। एतदभिप्रेत्यैव न्यायबोधिनीकारः आह एवं शीतस्पर्शवत्वादिलक्षणेषु जलत्वादीनां लक्षितावच्छेदकत्वं बोध्यम् इति। तत्र जलत्वं लक्षितावच्छेदकं लक्षणमपि एवं परिष्करणीयम् इति तस्य तात्पर्यम् अस्ति। अतः शीतस्पर्शसमानाधिकरण द्रव्यत्वव्याप्य जातिमत्वं जलस्य लक्षणम् इति स्थितम्। इतः परं विभागः जलं कतिविधं? पूर्वोदेव द्विविधमेव, नित्यम् अनित्यम्। अत्र बहुवचनप्रयोगः अस्ति इति कृत्वा अपशब्दः अस्ति कृत्वा तदाधारेण विवरणं करोमि। ताः आपः द्विविधाः भवन्ति। द्वैविध्यम् अस्ति। किं? नित्यम् अनित्यम् इति। नित्याः अनित्याश्च। नित्याः आपः काः भवन्ति? परमाणुरूपाः जलपरमाणवः नित्याः भवन्ति। अनित्याः द्व्यणुकादिक्रमेण समुद्रपर्यन्तभागः ये अनित्याः भवन्ति ते अनित्याः आपः भवन्ति इति विवेकः। अनित्याः आपः पुनः त्रिविधाः भवन्ति। कुतः? पूर्ववदेव शरीरम्, इन्द्रियं, विषयः। शरीरं कुत्र अस्ति? वरुणलोके प्रसिद्धम्। केचन एवं वदन्ति वरुणलोक एव शरीरम्।
वरुणलोक एव शरीरम् इति केषाञ्चित् अभिप्रायः। केषाञ्चित् अयम् अभिप्रायः वरुणलोकः इति कश्चन लोकः अस्ति, तत्र विद्यमानानां शरीरं जलशरीरम् इति। जलशरीरं भवतां किञ्चित् वक्तुं कथं भवति, सम्पूर्णं जलमयं भवति इति चेत् इदानीं सिनिमा मध्ये आगच्छति खलु अवेञ्जर्स् इत्यादिषु, तत्र एवम् अस्माभिः द्रष्टव्यं, तादृशं ज्ञायते। तादृशं जलं वरुणलोके अस्ति इति अभिप्रायः। केषाञ्चित् वरुणलोक एव वरुणभगवतः शरीरमेव इदम् इति केषाञ्चित् अभिप्रायः। उभयत्रापि शरीरम् अङ्गीक्रियते। अतः जलीयं शरीरं सर्वं जलमयं शरीरं तत्र भवति। इन्द्रियं किं, जलीयम् इन्द्रियं, जलस्वरूपम् इन्द्रियं किम् इति चेत् रसनेन्द्रियम्। अत्र जिह्वा अग्रे, तत्र टेस्ट् बड्स् इति उच्यते आङ्ग्लभाषायां, तदेव इन्द्रियं जिह्वा अग्रे भवन्ति। मध्यजिह्वायां किमपि न भवति चेत् टेस्ट् नानुभूयते, परन्तु अग्रे यद् भवति तत्र टच् भवति चेदेव रसः अनुभूयते। कुतः, तत्रैव इन्द्रियमस्ति। अतः रसनेन्द्रियं कुत्र भवति, जिह्वा अग्रे। जिह्वा नाम टङ्ग् इति आङ्ग्लभाषा उच्यते, तत् तस्य अग्रभागे विद्यमानम् इन्द्रियं, तस्य इन्द्रियस्य नाम रसनम् इति इन्द्रियं। रसनेन्द्रियं कुत्र भवति, जिह्वा अग्रे भवति। तच्च इन्द्रियं रसग्राहकं, रसज्ञानं जनयति। तत्र इन्द्रिये लड्डु स्थापयामश्चेत् तौ लड्डु स्वादु अस्ति इति ज्ञानं जनयति। तत् स्वादुता ज्ञानं सम्पादयति इन्द्रियम्। अतः ज्ञान रसग्रहजनकं, ग्रहः नाम ज्ञानं, रसज्ञानजनकम् इन्द्रियं भवति रसनेन्द्रियं। तत् जिह्वायाः अग्रे अस्ति। विषयः कः नाम यः इन्द्रियं न भवति, यः शरीरं न भवति, सः विषयः। तर्हि जलस्य विषयः कः, सरित्, समुद्र, कासारः इत्यादि सर्वं विषयः भवति इति जलनिरूपणं समाप्तम्। इतः परं तेजः, तृतीयं द्रव्यं भवति तेजः द्रव्यं। तस्य लक्षणम् उष्णस्पर्शवत्तेजः, तच्च द्विविधं, नित्यम् अनित्यं च, नित्यं परमाणुरूपम्, अनित्यं कार्यरूपं, पुनस्त्रिविधं, शरीरेन्द्रियविषयभेदाद्, शरीरम् आदित्यलोके, इन्द्रियं रूपग्राहकं चक्षुः, कृष्णताराग्रवर्ती, विषयश्चतुर्विधः, भौम दिव्य उदर्य आकरजभेदाद्, भौमं वह्न्यादिकम्, अभिन्दनं दिव्यं विद्युदादि, भुक्तस्य परिणामहेतुः उदर्यम् आकरजं सुवर्णादि इति तेजो निरूपण भागः तर्कसंग्रहे विद्यमानः। अत्र तेजो नाम कः, तेजो नाम यत्र उष्णस्पर्शः भवति सः तेजः, तत् तेजः। तेजः इति नपुंसकलिङ्गशब्दः, अतः यत्र उष्णस्पर्शः भवति तत् तेजः इति वक्तव्यं। तर्हि उष्णस्पर्शवत्वं तेजसः, षष्ठी स्थापनीया, अतः तेजसः लक्षणम् इति लब्धम्। उष्णस्पर्शवत्वं तेजसः लक्षणम्। इदं तेजः द्विविधं भवति, नित्यम् अनित्यं च। नित्यं पूर्ववद् परमाणुः एव, अनित्यं ज्वलकादिरूपं तेजः सर्वम् अनित्यमेव भवति। शरीरेन्द्रियविषयभेदात् अनित्यतेजः पुनः त्रिविधं भवति, शरीरम्, इन्द्रियं, विषयः इति भेदेन। तत्र शरीरं कुत्र अस्ति, आदित्यलोके, सूर्यभगवतः लोके, आदित्यलोके इदं प्रसिद्धमस्ति इति एकः, अथवा आदित्यस्यैव शरीरम् इदं शरीरं, किं शरीरं, तेजश्शरीरम् इति वा वक्तुं शक्यते। तत्र इन्द्रियं किम् इति चेत् चक्षुः, चक्षुरिन्द्रियं तेजस इन्द्रियं। कुतः इति चेत् पश्यन्तु, स्वादु अत्र त्वगिन्द्रियमस्ति, यत्किमपि अत्र स्पृष्टं चेदेव इन्द्रियं तत् गृह्णाति, अन्यथा नैव गृह्णाति। अत्र अस्ति शरीरं, मया अत्र अस्ति, हस्तस्थापिते, मया एवमेव भो अत्र शैत्यमस्ति, अत्र उष्णस्पर्शः अस्ति इति वक्तुं शक्यते वा, न शक्यते। अत्र टच् कृत्वा
मया वक्तुं शक्यते ओहो अत्र उष्णता अस्ति अत्र शीतता अस्ति इति वक्तुं शक्यते। तर्हि इन्द्रियं किं करोति विषयं प्राप्य तस्य ज्ञानं सम्पादयति खलु। तर्हि चक्षुः कथं ज्ञानं सम्पादनं कर्तव्यं भवति चक्षुषा तर्हि विषयान् सर्वान् अत्र नीत्वा स्थापयित्वा अस्माभिः वक्तव्यम् एवमस्ति किमस्ति इति। परन्तु एवं सर्वं स्थाप्यते चेत् किमपि नैव दृश्यते खलु। अतः किं कर्तव्यम् इति चेत् चक्षुः बहिर्गच्छति। अत एव आङ्ग्लभाषायां रेस् ऐ रेस् इति उच्यते। अत्र इतः चक्षुः किं करोति रेस् बहिः प्रेषयति। तत् रेस् किं कुर्वन्ति विषयान् गृह्णाति विषयान् गृहीत्वा ज्ञानं सम्पादयति। तर्हि चक्षुषः रेस् अस्ति इति अवश्यम् अङ्गीकर्तव्यम्। रेस् कस्य भवति तेजः पदार्थस्य रेस् भवन्ति अन्यस्य भवति वा नैव भवति। तर्हि चक्षुः तेजः एव इति अस्माभिः निर्णेतुं शक्यते। अतः चक्षुः रूपं गृह्णाति कलर् गृह्णाति इति चक्षुः तेजः पदार्थः रूपग्राहकं चक्षुः। तद् कुत्र अस्ति इदं सर्वं चक्षुर्वा न मध्ये यत् नील कलर् नाम ब्लैक कलर् मध्ये अस्ति स तु चक्षुर्वा न। तत्र मध्यभागे कृष्णताराग्रवर्ती कृष्णतायाः अग्रे यत् ब्लैक कलर् भागः अस्ति तस्य कृष्णतारा इति नाम। तादृश कृष्णतारायाः अग्रभागे मध्यभागे इति मध्यभागे एवं यदस्ति तत्र चक्षु इन्द्रियं विद्यते। अस्तु अत्र विषयः अपि चतुर्विधः भवति। अन्यत्र सर्वत्र इन्द्रियम् इति न शरीरम् इति न तद् विषयः इति अस्माभिः प्रतिपादितम्। अत्र तथा न प्रतिपादिते यतोहि विषये कश्चन भेदः अस्ति। विषयश्चतुर्विधः भौमं दिव्यम् उदर्यम् आकरजम् चेति चतुर्विधं तेजः अस्ति। तत्र भौमं नाम वह्न्यादिकं भौमं नाम वह्न्यादिकम् अस्माभिः यत् पाककरणाय वह्न्यादिकम् उपयुज्यते तत्सर्वं भौमतेजः भवति। दिव्यम् अद्भिः इन्धनं दीपनं यत्र भवति तत् तेजः किमुच्यते दिव्यमिति उच्यते। यथा विद्युत् लैट्निङ्ग् आगच्छति खलु विद्युत् तत्सर्वं दिव्यं तेजः। कुतः तत्र जलमेव इन्धनं भवति। मेघद्वये जलं भवति चेत् तद् सर्वदा मेघद्वयोः मेलनं भवति। सर्वदा इदम् आगच्छति वा नास्ति। कदा आगच्छति जलपूरितमेघयोः यत्र मेलनं जातं तदानीमेव खलु विद्युत् आगच्छति। तर्हि जलं तत्र इन्धनं जातं। ग्यास् सर्वदा भवति चेत् अग्निरागच्छति वा नास्ति। यदा ओपन् क्रियते बहिरागच्छति तदानीमेव तद्वदेव इन्धनेन पूरितं मेघः इदम् उत्पादयति। किम् उत्पादयति विद्युत् उत्पादयति। तर्हि तत्र जलमेव इन्धनं जातम् अग्नेः। ततः तादृशं तेजः भवति दिव्यं तेजः यथा विद्युदादि इति। अनन्तरं तृतीयं भवति शरीरे उदरभागे विद्यमानं तेजः उदर्यम् इति तेजः। जाठराग्नि डैजेशन् निमित्तं यत् तेजः अस्माकम् अपेक्षितमस्ति तत् तेजः उदर्यम् इति। वैश्वानरतेजः इति उच्यते खलु तदेव। तद् भुक्तस्य परिणामहेतुः उदर्यम् उदरे भवमिति उदर्यम्। तत् तेजः अस्माभिः उदर्यम् इति नाम्ना विषयपदार्थत्वेन स्वीक्रियते। अन्तिमः भवति आकरजं सुवर्णादि इति। आकरजं खननं कृत्वा यत् तेजः आगच्छति तत् तेजः आकरजम् इत्युच्यते। आकरे जातम् इति आकरजम्। तद् सुवर्णादिकं सुवर्णं रजतम् इत्यादिकं सर्वं भवति तेजः। सुवर्णं कथं तेजः चेत् तथा अग्रे पश्यामः। तत् विचारः अग्रे अस्ति। अस्तु इति एतावता तेजोनिरूपणान्तभागः सम्पन्नः। इतः परं वायुनिरूपणम् आरभ्यते। रूपरहितस्पर्शवान् वायुः सः द्विविधः
नित्यो नित्यश्च नित्यः परमाणुरूपः अनित्यः कार्यरूपः गुणस्त्रिविधः शरीरेन्द्रियविषयभेदाद् शरीरं वायुलोके इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ती विषयः वृक्षादिकम्पनहेतुः शरीरान्तः सञ्चारी वायुः प्राणः स च एकोऽपि उपाधिभेदात् प्राणापानादिसंज्ञां लभते इति वायुनिरूपणग्रन्थः। तत्र वायुः नाम कः इति चेत् वायौ यस्मिन् द्रव्ये रूपं न भवति स्पर्शस्तु भवति तत् द्रव्यं वायुः। वायौ रूपं नास्ति, कलर् नास्ति, कलर् से वायोः प्रत्यक्षं भवितुमर्हति खलु। अरे अयं वायुः गच्छति, अरे ब्लैक् कलर् वायु, ग्रीन् कलर् वायु इति वक्तुं शक्यते खलु। तथा नास्ति। अतः वायौ रूपं नास्ति, कलर् नास्ति, स्पर्शस्तु अस्ति, चिल् ब्रीस् इति उच्यते खलु। तर्हि वायौ स्पर्शस्तु अस्ति, इदं नास्ति, रूपं नास्ति। अतः रूपरहितः स्पर्शवान् यः भवति सः वायुः इति उच्यते। तर्हि अंशद्वयमस्ति, रूपं न भवति स्पर्शस्तु भवति इति। तर्हि लक्षणं कथं वक्तव्यं चेत् रूपरहितत्वे सति स्पर्शवत्वम् इति वक्तव्यं। रूपरहितत्वे नाम रूपाभाववत्वे, रूपाभावः भवति स्पर्शस्तु अस्ति इति चेत् तदेव वायुः। तर्हि रूपाभाववत्वे रूपरहितत्वे सति स्पर्शवत्वं वायोः लक्षणम् इति। अत्र अयं वायुः द्विविधः, नित्यः अनित्यः इति पूर्ववदेव। नित्यः परमाणुः, अनित्यः तदन्यः कार्यजातः सर्वोऽपि। पुनः त्रिविधः, शरीरम् इन्द्रियं विषयः इति भेदेन। वायुशरीरं वायुलोके प्रसिद्धं। वायवीयम् इन्द्रियं किं? त्वगिन्द्रियं, चर्मोपरि विद्यमानं त्वगिन्द्रियम्। इदं त्वगिन्द्रियं कुत्र अस्ति? सर्वशरीरवर्ति, सर्वशरीरावच्छेदन इदमस्ति। किमस्ति? त्वगिन्द्रियमस्ति। अतः त्वगिन्द्रियं वायवीयं तत् किं करोति? स्पर्शं गृह्णाति, स्पर्शग्राहकं। स्पर्शग्राहकं त्वगिन्द्रियं सर्वशरीरवर्ति, सर्वशरीरे अवच्छेदन अस्ति इति। विषयः कः? वृक्षादिकम्पनहेतुः। वृक्षादिकम्पनहेतुः वायुः, सः विषयः भवति। इदानीम् एका शङ्का अस्ति, अस्माकं जीवनाय कश्चन वायुः अपेक्षितः खलु, प्राणः इति। सः प्राणः कुतः नोक्तः इति चेत् सः अतिरिक्तः विषयः चेत् न, सोऽपि वायुः एव। सः वायुः शरीरान्तः सञ्चारी वायुः, शरीरस्य अन्तः एव सञ्चरते इति। सः वायुः, सः प्राणः वायुरेव, अतिरिक्तं नास्ति, विषयः वायुरेव इति। तदुपरि शङ्का, शरीरे एक एव वायुरस्ति वा? नास्ति, पञ्चवायुः अस्ति खलु। प्राणः, अपानः, व्यानः, उदानः, समानः इति पञ्चवायवः सन्ति खलु। कथम् एक एव इति उच्यते इति चेत्, एक एव वायुः कुत्र कुत्र कस्मिन् कस्मिन् शेषे तिष्ठति चेत् तत्तत् प्रदेशावच्छेदन सत्तन्नाम लभते। उदाहरणार्थं मया पूर्वमेव उक्तम्, एक एव नारायणः सत्तत् मन्दिरेषु सत्तदर्चाविग्रहविशिष्टत्वेन रूपेण अन्यदन्यं नाम यत् प्राप्नोति, तद्वदेव एक एव वायुः अत्र अस्ति चेत् एकं नाम स्वीकरोति, पृष्ठे अस्ति चेत् एकं नाम स्वीकरोति, हृदये अस्ति चेत् एकं नाम स्वीकरोति, उदरे अस्ति चेत् एकं नाम स्वीकरोति इति। शरीरे भवति चेत् अन्यं नाम स्वीकरोति इति स्थानभेदेन नामभेदः लब्धः। अतः एक एव वायुः उपाधिभेदात्, स्थानभेदात् नाम प्राण अपान इति संज्ञां नाम नेम लभते, स्वीकरोति, प्राप्नोति इति अर्थः। इदानीं न्यायबोधिनी। एवं पृथिव्यादित्रकं निरूप्य वायुं निरूपयति रूपरहित इति। रूपरहितत्वे सति स्पर्शवत्वं वायोः लक्षणं सति सप्तम्याः विशिष्टार्थकतया रूपरहितत्वविशिष्टस्पर्शवत्वं वायोर्लक्षणं विशेषणांशानुपादाने स्पर्शवत्वमात्रस्य लक्षणत्वे पृथिव्यादित्रिके अतिव्याप्तिः तद्वारणाय विशेषणोपादानं तावन्मात्रोपादाने आकाशादावति व्याप्तिः तद्वारणाय विशेष्योपादानम् इति एतावता
वायुनिरूपणस्य न्यायबोधिनी भागः। अस्तु, इदानीं पृथिव्यादि त्रिकं निरूप्य, नाम पृथिवी जलं तेजः, एतत् त्रितयं निरूप्य वायुं चतुर्थं द्रव्यं निरूपयति ग्रन्थकारः रूपरहित इति वाक्येन। मया पूर्वमेव लक्षणम् उक्तं, ग्रन्थकारः अपि तदेव अवोचत्। किमिति? रूपरहितत्वे अस्ति स्पर्शवत्वं वायोः लक्षणम् इति। सति इति आगच्छति, सति नाम प्लस् इत्यर्थः, तावदेव रूपरहितत्वं प्लस् स्पर्शवत्वम् इति अर्थः विवक्षितः। परन्तु अत्र सति इति पदं योजितमस्ति। सति इत्यस्य कः अर्थः चेत् सति इति पद समभिव्याहारे सप्तमी विभक्तिरपि अस्ति, रूपरहितत्वे सति इति अस्ति। तर्हि रूपरहितत्वे इति सप्तमी विभक्तिरस्ति, सत्पार्श्वे सति अस्ति। तर्हि एतादृशस्थले सप्तम्याः सतिसप्तमी इति नाम। किं नाम? सतिसप्तमी इति नाम। यस्य च भावे भावलक्षणं वा, तत्र किमपि एवम् उक्तमस्ति, विस्मृतं, क्षन्तव्यः। तत्र एवं प्रतिपादितमस्ति, सतिसप्तम्याः विचारः तत्र कृतः। सतिसप्तमी इति काचित् सप्तमी अस्ति, नाम सप्तमी अनन्तरं सति इति योजनीयम् इति। तस्य कः अर्थः? सतिसप्तम्याः कः अर्थः? नाम सप्तमी नाम अस्ति इत्यर्थं बोधयति, वृत्ति आधेयत्वं बोधयति। सतिसप्तमी इति किं बोधयति? सतिसप्तमी विशिष्टम् अर्थं बोधयति, एतादृश विशेषणविशिष्टम् इति। नाम स्पर्शवत्वे रूपरहितत्वे सति इति चेत् रूपरहितत्वविशिष्टम् इति बोधयति। सतिसप्तम्याः विशिष्टम् इत्यर्थः, विशिष्टार्थकतया इति अस्ति। विशिष्टम् इति अर्थं बोधयति, नाम रूपरहितत्वविशिष्ट स्पर्शवत्वं वायोः लक्षणम् इति अर्थः लब्धः। रूपरहितत्वे स्पर्शवत्वं नाम रूपरहितत्वविशिष्टस्पर्शवत्वं वायोः लक्षणम् इति वायुलक्षणं पर्यवसन्नं भवति। इदानीं शङ्का, भो भवता पूर्वं तावत् एकैकस्य द्रव्यस्य एकैकं लक्षणम् उक्तं। पृथिव्याः गन्धवत्वं, जलस्य शीतस्पर्शवत्वं, तेजसः उष्णस्पर्शवत्वम्। अत्रापि तादृशम् एकमेव खलु वक्तव्यं। किमर्थं जलद्वयम् उक्तमस्ति? नाम पायिण्ट्स् द्वयं किमर्थम् उक्तं? रूपरहितत्वमिति एकं पायिण्ट्, अनन्तरमस्ति स्पर्शवत्वमिति अपरं। तर्हि द्वयं किमर्थम्? अत्र विशिष्टम् इति उच्यते चेत् यत् फस्ट् अस्ति तत् विशेषणं, यत् सेकेण्ड् भवति तत् विशेष्यम्। इदानीं मया फस्ट् किम् उक्तं? रूपरहितत्वविशिष्टस्पर्शवत्वम् इत्युक्तं। तर्हि मया फस्ट् रूपरहितत्वम् उक्तमस्ति। तर्हि रूपरहितत्वं विशेषणं, विशेष्यं किं? स्पर्शवत्वं विशेष्यं। तर्हि रूपरहितत्वविशिष्टस्पर्शवत्वम् इति स्थले विशिष्टे विशेष्यं सेकेण्ड्, यत् रूपवत्वं तत् विशेष्यं। विशेषणं भवति क्षन्तव्यः, स्पर्शवत्वं विशेष्यं, रूपरहितत्वं विशेषणम् इति स्थितिरस्ति। इदं सर्वं शार्ट्कट् सूच्यते। क्रमेण वक्तव्यं चेत् बहु समयः अपेक्षितः, अस्माकं तादृश समयः नास्ति। अतः शीघ्रतया विशिष्टं नाम किं, विशेषणं नाम किं, विशिष्यं नाम किं, विशेष्यं नाम किम् इति यथा अवगमः भवति तथा मया उक्तमस्ति। यत्र भवतां विशिष्ट इति पदप्रयोगः दृष्टः तत्र फस्ट् यद् भवति तत् विशेषणं। कुत्र विशेषणम् इति चेत् द्वितीयं यत् पदमस्ति तत्र विशेषणम् इति तदेव विशेष्यं भवति इति अस्माभिः ज्ञातव्यम्। इदानीं शङ्का, रूपवत्वं स्पर्शवत्वमित्येव लक्षणं भवतु, रूपरहितत्वमिति मास्तु। नाम वायुः नाम किं? यत्र स्पर्शः भवति स एव वायुः इति अर्थो लब्धः। इदं समीचीनं वा? नाम स्पर्शः यत्र भवति सः वायुः इति चेत् पृथिव्यामपि घटेपि स्पर्शः अस्ति, मम हस्तेपि स्पर्शः अस्ति, तर्हि मम हस्तः वायुः भवति वा? न भवति। तर्हि इदं लक्षणम् अतिव्याप्तं, नाम वायोः लक्षणम् अस्माभिः उच्यते। तर्हि इदं लक्षणं कुत्र समन्वयं प्राप्नुयात्? वायावेव समन्वयं प्राप्नुयात्। परन्तु इदं लक्षणं कुत्र गतम् इदानीं? वायु अतिरिच्य पृथिव्यापि आगतमस्ति। अतः स्पर्शवत्वं मात्रं न लक्षणं, तत्र अतिव्याप्तिदोषः। अलक्ष्ये लक्षणसत्वं, यत् लक्ष्यं न भवति तत्रापि भवदुक्त लक्षणं गच्छति चेत् तत्र अतिव्याप्तिदोषः भवति। अतः वायुलक्षणं केवलं स्पर्शवत्वं न, किन्तु इदमपि ऐड् कर्तव्यं। किं तद्?
रूपरहितत्वमपि ऐड् कर्तव्यं तर्हि रूपरहितत्वविशिष्टस्पर्शवत्वमेव लक्षणं तिष्ठति पृथिव्यां स्पर्शः अस्ति चेदपि रूपमपि अस्ति रूपरहितत्वविशिष्टस्पर्शः तत्र नास्ति रूपविशिष्टस्पर्शः भवति रूपरहितत्वविशिष्टस्पर्शस्तु न भवति तत्र रूपमपि अस्ति खलु पृथिव्यां घटे रूपमस्ति हस्ते रूपमस्ति खलु स्पर्शः अस्ति रूपमपि अस्ति कलर् अस्ति खलु अतः अयम् हस्तः स्पर्शविशिष्टः एव परन्तु रूपरहितत्वविशिष्टस्पर्शवान् वा न रूपविशिष्टस्पर्शवान् रूपसहितस्पर्शवान् रूपरहितसहितस्पर्शवान् न अवगतं वा अतः अत्र अतिव्याप्तिर्नास्ति अस्तु तर्हि रूपरहितत्वमेव लक्षणं भवतु विशेष्यांशः मास्तु स्पर्शवत्वमित्यंशः मास्तु रूपरहितत्वं वायोः लक्षणम् इत्येव उच्यताम् इति चेत् तर्हि पृथिव्याम् अतिव्याप्तिर्न भवति पृथिव्यां सर्वत्र रूपमस्ति पृथिव्यां रूपमस्ति जले रूपमस्ति तेजसि रूपमस्ति जले रूपमस्ति सैन्स् जनाः आर्डर्लेस् कलर्लेस् वाट् टेस्ट्लेस् इति वदन्ति अस्माभिः तथा नोच्यते कलर् अस्ति चेदेव खलु तस्य प्रत्यक्षं दृश्यते तर्हि वायुवत् पानं कर्तुं शक्यते जलस्यापि तथा नास्ति खलु जलस्य दर्शनम् अस्ति इति कृत्वा खलु अस्माभिः इदं जलमित्युच्यते जलस्य दर्शनं नास्ति कथं तत् स्वीकृत्य पानं कुर्मः अतः जलस्य कलर् अस्ति श्वेतवर्णः इति शास्त्रे प्रतिपाद्यते अत्र जले अतिव्याप्तिर् न भवति रूपमस्ति तेजसि अतिव्याप्तिर्न भवति रूपमस्ति स्पर्श नास्ति रूपमस्ति अतः रूपरहितत्वमिति लक्षणं सम्यगेव खलु अस्ति इति चेत् न सम्यक् नास्ति यतोहि रूपरहितत्वमिति लक्षणम् आकाशेपि अस्ति आकाशे स्पेस् मध्ये रूपमस्ति वा कलर् एव नास्ति खलु स्पेस् एम्प्टी इत्येव आकाशः तर्हि आकाशे आकाशब्दः पुल्लिङ्गेपि अस्ति नपुंसकलिङ्गेपि अस्ति अतः आकाशमिति प्रयोक्तुं शक्यते आकाशः अपि प्रयोक्तुं शक्यते तर्हि आकाशः एम्प्टी स्पेस् तत्र कलर् एव नास्ति रूपं नास्ति तर्हि रूपरहितत्वमिति लक्षणं तत्रापि अस्ति अतः अतिव्याप्तिः भवति अस्य लक्षणस्य तद्वारणाय विशेष्यजलस्य रूपवत्वं स्पर्शवत्वम् इत्यस्यापि योजनं कर्तव्यम् आकाशे रूपं यथा नास्ति तथा स्पर्शोऽपि नास्ति इति कृत्वा रूपरहितत्वविशिष्टस्पर्शस्तु नास्ति स्पर्शाभावः एव अस्ति स्पर्शस्तु नास्ति अतः रूपरहितत्वविशिष्टस्पर्शवत्वम् आकाशे नास्ति नातिव्याप्तिः अतः इदं लक्षणं सम्यगेव अस्ति इति वायुनिरूपणं जातम् इतः परं कश्चन विचारः आरभ्यते यदि अस्य समाप्तिः इदानीं कर्तुं शक्यते वा इति न ज्ञायते मया अतः इदानीं प्रश्नस्य अवकाशः भवति चेत् प्रश्नसमाधानं करोमि अन्यथा इदं किञ्चित् आरम्भं करोमि इदानीं इतोपि 15 मिनिट्स् अस्ति अस्ति खलु अस्तु तर्हि पाठयामि अत्र लक्षणस्य दूषणत्रयमिति उक्तं खलु अव्याप्तिः अतिव्याप्तिः असम्भवः इति अव्याप्तिः नाम का असम्भवः नाम का कः अतिव्याप्तिः नाम का इति जिज्ञासा जिज्ञासा नाम किं वो मनुष्य नाम कः वो चेत् मनुष्यस्य डेफिनेशन् किम् इति खलु जिज्ञासा अहं मनुष्यः कः इति न जानामि चेत् मनुष्यस्य डेफिनेशन् वक्तव्यं लक्षणं वक्तव्यं तर्हि अव्याप्तिः नाम का अव्याप्तेः लक्षणं किम् अतिव्याप्तेः लक्षणं किम् असम्भवस्य लक्षणं किम् इति जिज्ञासा इदानीं तत्र न्यायबोधिनीकाराः स्पष्टं कथयन्ति अतिव्याप्तिर्नाम अलक्ष्ये लक्षणसत्वं यथा गोः शृङ्गित्वं लक्षणं कृतं चेत् लक्ष्यभूत गोभिन्न महिषादौ अतिव्याप्तिः तत्रापि शृङ्गित्वस्य विद्यमानत्वात् स्पष्टम् अतिव्याप्तिः नाम का इति चेत् अलक्ष्ये लक्षणसत्वम् अलक्ष्यं नाम किं लक्ष्यभिन्नम् अलक्ष्यं नाम लक्ष्यभिन्नम् अलक्ष्ये नाम लक्ष्यभिन्ने इति अर्थः लक्ष्यभिन्ने लक्षणसत्वं भवता यद् लक्षणमिति उच्यते तत् अस्ति चेत् अतिव्याप्तिर्दोषः भवति उदाहरणं गौः लक्षणं किं गोः लक्षणं किं गौः नाम गाय् हिन्दी भाषायां वदामि क्षन्तव्या कौ
माड् गोः लक्षणं किम् इति जिज्ञासा तत्र कश्चन वदति शृङ्गित्वमेव लक्षणम् इति वदति नाम यत्र वस्तुनि शृङ्गित्वं भवति नाम इदं हार्न्स् भवति तदेव गौः इति अर्थः लभ्यते इदं समीचीनं वा न शृङ्गित्वं गवि एव अस्ति वा अन्यत्र कुत्रापि नास्ति वा बफलो मध्ये नास्ति वा अस्ति खलु बफलो मध्ये शृङ्गः अस्ति खलु शृङ्गमस्ति खलु तर्हि लक्ष्यं गौः लक्ष्यभिन्नं महिषादिकं तत्रापि इदं लक्षणं यद् भवता उक्तं शृङ्गित्वमिति तद् अस्ति तर्हि अलक्ष्ये लक्षणम् अस्ति चेत् इदं लक्षणं भवितुं नार्हति कुतः अतिव्याप्तिदोषः आगच्छति अतः शृङ्गित्वं न लक्षणं कुतः अतिव्याप्तिसद्भावात् कुतः अतिव्याप्तिः तत्र अलक्ष्ये तस्य विद्यमानत्वात् अलक्ष्ये महिषेऽपि गोभिन्ने अलक्षणं गोभिन्न लक्ष्यभिन्नं लक्ष्यं गौः लक्ष्यभिन्नं गोभिन्नं महिषं तत्रापि इदमस्ति किमस्ति शृङ्गित्वमस्ति अतः अलक्ष्ये महिषेऽपि शृङ्गित्वमस्ति इति कृत्वा अत्र अतिव्याप्तिदोषः भवति इदमेव अतिव्याप्तिः इत्युच्यते अवगतं वा अस्तु नेक्स्ट् अव्याप्तिर्नाम का इति चेत् लक्ष्यैकदेश आवृत्तित्वम् इदानीमेव अस्माभिः पठितं लक्ष्यैकदेश आवृत्तित्वं लक्ष्यस्य एकदेशम् एकस्मिन् भागे नाम एकः गौः अस्ति तत्र शिरोभागे अस्ति पुच्छभागे नास्ति इति न गो शब्दस्य एकः गोः इति नार्थः गोत्वविशिष्टः सर्वं गौः विवक्षितमस्ति अत्र सर्वे गावः विवक्षिताः भवन्ति तर्हि सर्वेषु गोव्यक्तिषु सर्वासु गोव्यक्तिषु एकस्मिन् भागे गोभागे किं भवति लक्षणं न भवति चेत् अव्याप्तिः दोषः इति उच्यते उदाहरणं नीलरूपं ब्लैक कलर गोः लक्षणम् इति मया उच्यते ब्लैक कलर एव गोः लक्षणम् इति मया उच्यते इदं सम्यक् भवति वा नीलरूपं लक्षणं वचि सम्यक् भवति वा नाम यद्यद् गौः भवति तत् सर्वं ब्लैक कलर एव भवति इति अर्थः लभ्यते सम्यक् अस्ति वा जर्सी गौ ब्लैक कलर न भवति प्रायः अस्माकं यद् गौः अस्ति तत्सर्वं रक्तवर्णे वा ब्रौन् कलर वर्णे वा भवति तर्हि श्वेतवर्णे गवि श्वेतगवि रक्तगवि इदं लक्षणं नास्ति नीलरूपम् इति लक्षणं नास्ति तर्हि गो लक्ष्यतावच्छेदक गोत्वविशिष्टः भवति श्वेतगौः अपि भवति रक्तगौः अपि भवति नीलगौरपि भवति तत्र त्रिषु गोषु कुत्र नीलरूपम् अस्ति नीलगो मध्ये एव नीलरूपम् अस्ति रक्तगो मध्ये नास्ति श्वेतगो मध्ये नास्ति तर्हि लक्ष्यतावच्छेदक एकदेशे नीलगो मध्ये रक्तगो मध्ये नीलरूपं नास्ति अतः इदं लक्षणम् अव्याप्तं भवति लक्ष्ये एकदेशे न भवति इति अव्याप्तिदोषः तदेव उच्यते यथा गोः नीलरूपवत्वं लक्षणं कृतं चेत् इदं लक्षणत्वेन अस्माभिः स्वीकृतं चेत् लक्षणं नास्ति वस्तुतः लक्षणत्वेन स्वीक्रियते चेत् तत्र दोषः भवति अतः इदं लक्षणं न भवति लक्षणं कृतं चेत् लक्ष्यतावच्छेदक आश्रयीभूत लक्ष्यतावच्छेदकं किं कस्य लक्षणम् उच्यते गोः लक्षणम् उच्यते तर्हि लक्ष्यं गौः लक्ष्यतावच्छेदकं किं भवति गोत्वं गो गवि विद्यमानः असाधारणो धर्मः गोत्वं भवति तर्हि लक्ष्यतावच्छेदकं गोत्वं गोत्व आश्रयः किं किं भवति रक्तगौ भवति श्वेतगौ भवति नीलगौ भवति तत्र एकस्मिन् गवि रक्तगवि अथवा श्वेतगवि नीलरूपं नास्ति इति कृत्वा तत्र लक्ष्ये एकदेश वृत्तित्वम् अस्तित्वं नास्ति अवृत्तित्वमेव अस्ति इति कृत्वा अत्र अव्याप्तिर्भवति अस्तु तृतीयः दोषः भवति असम्भवः इति दोषः असम्भवो नाम लक्ष्यमात्र अवृत्तित्वं लक्ष्ये कदापि न तिष्ठति लक्ष्ये कदापि न तिष्ठति उदाहरणार्थं दुर्योधनः सत्पुत्रः सत्पुत्रत्वं दुर्योधनस्य लक्षणं चेत् न भवति जानामि धर्मं न च मे प्रवृत्तिः जानाम्यधर्मं न च मे निवृत्तिः इति स्वयमेव वदति अतः
सत्पुत्रत्वं कदापि तत्र नास्ति। तर्हि कदापि यः धर्मः न भवति स एव धर्मः तस्य लक्षणम् उच्यते चेत् असम्भवः दोषः। न सम्भवति इति असम्भवः, कदापि न सम्भवति तत्। यथा एकशफवत्वम्, एकशफवत्वं नाम गोः पादे एवं दृश्यते द्वयं, हूफ् इति आङ्ग्लभाषायाम् उच्यते, हूफ् इति। अस्माभिः किम् उच्यते तमिळ्भाषायां कोळम्बु, कुळम्बु, कोळम्बु नास्ति, साम्बार् नास्ति, कुळम्बु इति उच्यते। तत्र एकैकस्मिन् पादे द्वयं द्वयं भवति, एवं भवति। अश्वस्य तु एकं भवति, गोः तावत् एकैकस्मिन् पादे द्वयं द्वयं भवति। तर्हि कश्चन वदति तस्य संस्कृते नाम अस्ति शफम् इति नाम, हूफ् इत्यस्य संस्कृते नाम शफम् इति नाम। तत्र एकशफं मया उच्यते गोः लक्षणं किम् इति चेत् एकशफवत्वम्, एकमेव शफं भवति इति उच्यते चेत् इदं कदापि न सम्भवति। सर्वत्रापि गोषु शफद्वयमेव अस्ति, एकशफं कुत्रापि गवि नास्ति इति कृत्वा एकशफवत्वं कुत्रापि गवि नैव तिष्ठति इति असम्भवः दोषः। लक्ष्यमात्रे, मात्रे नाम सामान्ये सर्वत्र इत्यर्थः, सर्वत्र लक्ष्ये नैव तिष्ठति एकशफवत्वम्। अतः इदम् असम्भवलक्षणं भवति, लक्ष्यमात्र अवृत्तित्वम् इति। एतावता अव्याप्तेः लक्षणमुक्तम्, अतिव्याप्तेः लक्षणमुक्तम्, असम्भवस्य लक्षणमुक्तम्। एतादृशदोषत्रयरहितः कश्चन धर्मः भवति चेत् स एव धर्मः किं भवति, लक्षणं भवति। यथा गोः सास्नादिमत्वं, तर्हि गोः लक्षणं किं, शृङ्गित्वं नास्ति, नीलरूपं नास्ति, एकशफवत्वं नास्ति, तर्हि किं तद् लक्षणं, गौः नाम किम् इति चेत् तत्र तस्य एतद् भागे कण्ठभागे एवं दृश्यते, एवं गच्छति, तस्य सास्ना इति उच्यते। एतादृश सास्नादिमत्वम्, इतोपि किञ्चित् केचन अवयवाः सन्ति, तत् मिलित्वा सास्नादिमत्वम्, आदिपदेन गोत्वम् लिख्यते। सास्नादिमत्वं, सास्नानाम् इदम् एवम् आगच्छति गोः, तत् सास्नादिमत्वं गोः लक्षणं। कुतः, तत्र अव्याप्तिर्नास्ति, अतिव्याप्तिर्नास्ति, असम्भवोऽपि नास्ति। कुतः, गवि अस्ति चेदेव असम्भवो नास्ति, एकत्र अस्ति चेत् असम्भवः गच्छति, अस्ति खलु, कुत्रचित् अस्ति चेत् असम्भवः गच्छति। तर्हि सर्वत्र गवि अस्ति वा, सर्वत्र गवि सास्ना अस्ति, अतः अव्याप्तिरपि नास्ति, सर्वत्र अस्ति। अस्तु, गवि अपेक्षया अलक्ष्ये कुत्रापि अस्ति वा, नास्ति, तर्हि अतिव्याप्तिरपि नास्ति। तर्हि लक्ष्ये सम्पूर्णमस्ति, अलक्ष्ये कुत्रापि नास्ति इति कृत्वा इदं फुल् पैकेज् जातम्, अत्रैव पैकेज् जातम् इति कृत्वा इदमेव गोः लक्षणं सम्पन्नम् इति। यत् अत्र अव्याप्तिदोषः नास्ति, अतिव्याप्तिदोषः नास्ति, असम्भवदोषः नास्ति, अतः दोषत्रयरहितो धर्मः भवति सास्नादिमत्वम्। अतः इदं लक्षणं भवति गोः इति एतावता सम्पन्नम्। अस्य निष्कृष्टं लक्षणम् उक्तमस्ति, परन्तु तत् श्वः पठामः, अद्य इदं समापयामः। आचार्यः समाप्तमिदम्। धन्यवादाः। अस्माकं संयोजकवर्यान् मुकुन्दाचार्यान् सम्प्रार्थ्यन्ते, धन्यवादसमर्पणाय। प्रतिदिनं किमर्थम् आचार्य? प्रतिदिनमपि वक्तव्यमिति नियमः। ओहो, इदानीं वक्तुं शक्यते वा? नमस्ते। अद्यदिन कार्यक्रमस्य पाठान् पाठित अनुग्रहं कृतवत्यः श्री के नरसिंहन् महाभागेभ्यः सर्वेषां पक्षतः करोमि। एवं अन्येषां छात्राणाम् अध्यापकानां च सर्वेषां कृते धन्यवादान् समर्प्य विरमामि। धन्यवादाः सर्वेभ्यः। श्वः वदन्तु।